संकीर्तनं गोविन्द गोविन्द। ओम श्री गुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ चतुश्चत्वारिंशोऽध्यायः। श्रीशुक उवाच एवं चर्चितसङ्कल्पो भगवान् मधुसूदनः आससादात चाणूरं मुष्टिकं रोहिणीसुतः हस्ताभ्यां हस्तयोर्बद्ध्वा पद्भ्याम् एव च पादयोः विचकर्षतोरन्योन्यं प्रसह्य द्विजिगीषया अरत्निद्वे अरत्निभ्यां जानुभ्यां चैव जानुनि शिरशीर्ष्णोरसोरस्तौ अन्योन्यम् अभिजग्नतुः। शिरः शीर्ष्णा उरसा उरः तौ परिभ्रामणविक्षेप परिरम्भावपातनैः उत्सर्पणापसर्पणैः चान्योन्यं प्रत्यरुन्धताम् उत्तापनैरुन्नयनैः चालनैस्तापनैरपि परस्परं जिगीषन्तो अपचक्रतुरात्मनः तद्बलाबलवद्युद्धं समेता सर्वयोषितः ऊचुः परस्परं राजन् सानुकम्पावरुतशः महानयं बता धर्म येषां राजसभासदां ये बलाबलवद्युद्धं राज्ञोन्विच्छन्ति पश्यतः क्व वज्रसार सर्वाङ्गो मल्लौ शैलेन्द्रसन्निभौ क्वचाति सुकुमाराङ्गौ किशोरौ नाप्तयौवनौ धर्मव्यतिक्रमो ह्यस्य समाजस्य ध्रुवं भवेत् यत्राधर्मसमुत्तिष्ठेन न स्तेयं तत्र कर्हिचित् न सभां प्रविशेत् प्राज्ञः सभ्यदोषान् अनुस्मरन् अब्रुवन् विब्रुवन्नज्ञो नरः किल्बिषमश्नुते वल्गतः शत्रुमभितः कृष्णस्य वदनाम्बुजं वीक्ष्यतां श्रमवायुक्तं पद्मकोशमिवाम्बुभिः किं न पश्यत रामस्य मुखमाताम्रलोचनं मुष्टिकं प्रति सामर्श्यं हाससंरम्भशोभितं पुण्याबत व्रजभुवो यदयं नृलिङ्ग गूढः पुराणपुरुषो वनचित्रमाल्यः गाः पालयन् सगभलक्वनयंश्च वेणुं विक्रीडयाञ्चति गिरित्ररमार्चिताङ्घ्रिः गोप्यस्तपः किमचरन्यदमुष्यरूपं लावण्यसारमसमूर्ध्वमनन्यसिद्धं दृग्भिः पिबन्त्यनुसवाभिनवं दुरापम् एकान्तधाम यशसः श्रिय ऐश्वरस्य यादोहने वहनने मतनोपलेप प्रेङ्केङ्कनार्भरुदितोक्षणं मार्जनादौ गायन्ति चैनमनुरक्तधियो श्रुकण्ठ्यो धन्या व्रजस्त्रियवुरुक्रमचित्तयानाः प्रातर्व्रजाद्व्रजता विशतश्च सायं गोभिः समं क्वणयतोऽस्य निशम्य वेणुं निर्गम्य तूर्णमबलाः पतिभूरि पुण्याः पश्यन्ति सस्मितमुखं सदयावलोकम् एवं प्रभाषमानासु स्त्रीषु योगेश्वरो हरिः शत्रुं हन्तुं मनश्चक्रे भगवान् भरतर्षभ सभया स्त्रीगिरः श्रुत्वा पुत्रस्नेहशुचातुरौ पितरावन्वतप्येतां पुत्रयोरबुधौ बलं तैस्तैर्नियुद्धविधिभिः विविधैरच्युतेतरौ युयुधाते यतान्योन्यं
तथैव बलमुष्टिकौ भगवद्गात्रनिष्पातैः वज्रनिष्पेषनिष्ठुरैः चाणूरो भज्यमानाङ्गो मुहुर्ग्लानिमवापः सश्येन वेग उत्पत्य मुष्टीकृत्य करावुभौ भगवन्तं वासुदेवं क्रुद्धो वक्षस्य बाधत नाचलत्तत्प्रहारेण मालाहत इव द्विपः बाहोर्निगृह्य चाणूरं बहुशो भ्रामयन् हरिः भूपृष्ठे पोतयामास तरसा क्षीणजीवितं विस्रस्ता कल्पकेशस्रगीन्द्रध्वज इवापतत् तथैव मुष्टिकः पूर्वं स्वमुष्ट्याभिहतेन वै बलभद्रेण बलिना तलेनाभिहतो भृशं प्रवेपितसरुधिरम् उद्वमन्मुखतोर्दितः व्यसुः पपातोर्व्युपस्थे वाताहत इवाङ्घ्रिपः ततः कूटमनुप्राप्तं रामः प्रहरतां वरः अवधिलीलया राजन् सावज्ञं वाममुष्टिना तर्येव हि शलकृष्ण पदापहत शीर्षकः द्विधा विदीर्णस्तोशलकः उभावपि निपेततुः चाणूरे मुष्टिके कूटे शले तोशलके हते शेषाः प्रदुद्रुवुर्मल्लाः सर्वे प्राणपरिप्सवः गोपान् वयस्यानाकृष्य तैः संसृज्य विजह्रतुः वाद्यमानेषु तूर्येषु वल्गन्तौरुतनूपुरौ जनाः प्रजहृषुः सर्वे कर्मणा रामकृष्णयोः ऋते कंसं विप्रमुख्याः साधवः साधु साध्विति हतेषु मल्लवर्येषु विद्रुतेषु च भोजराट् न्यवारयत् स्वतूर्यानि वाक्यं चेदमुवाचः निस्सारयत दुर्वृत्तौ वसुदेवात्मजौ पुरात् धनं हरत गोपानां नन्दं बध्नीत दुर्मतिं वसुदेवस्तु दुर्मेधा अन्यतामाश्वसत्तमः उग्रसेनः पिता चापि सानुगः परपक्षगः एवं विकत्तमाने वै कंसे प्रकुपितो व्ययः लगिं नोत्पत्य तरसा मञ्चमुत्तुङ्गमारुहत् तमाविशन्तमालोक्य मृत्युमात्मनासनात् मनस्वी सहसोत्थाय जगृहे सोऽसि चर्मणि तं खड्गपाणिं विचरन्तमाशु श्येनं यथा दक्षिणसव्यमम्भरे समग्रहिद्दुर्विषहोग्रतेजा यतोरगं ताक्ष्यसुतः प्रसह्य प्रगृह्य केशेषु चलत्किरीटं निपात्य रङ्गोपरि तुङ्गमञ्चात् तस्योपरिष्टा स्वयमब्जनाभः पपात विश्वाश्रयात्मतन्त्रः तं सम्परेतं विचकर्ष भूमौ हरिर्यते भं जगतो विपश्यतः हाहेति शब्दः सुमहांस्तदाभूत् उदीरितः सर्वजनैर्नरेन्द्र स नित्यतोद्विग्नधिया तमीश्वरं बिभन् वदन् वा विचरन् स्वपन् श्वसन् ददर्श चक्रायुधमग्रतो यतः तदेव रूपं दुरवापमाप तस्यानुजा भ्रातरोष्टौ कङ्कण्यग्रोधकादयः अभ्यधावन्नभिक्रुद्धा भ्रातुर्निर्वेशकारिणः तथातिरभसांस्तांस्तु संयत्तान् रोहिणीसुतः अहन् परिगमुद्धम्य पशून् इव मृगाधिपः
नीदुर्दुन्दुभयो व्योम्नि ब्रह्मेशाध्या विभूतयः पुष्पैः किरन्तस्तं प्रीताः शशंसूर्ननृतुस्त्रियः तेषां स्त्रियो महाराज सुहृन्मरणदुःखिताः तत्राभियुर्विनिघ्नन्त्यः शीर्षाण्यश्रुविलोचनाः शयानान् वीरशय्यायां पतीनालिङ्ग्यशोचतीः विलेपुसुस्वरं नार्यो विसृजन्त्यो मुहुः शुचः हा नाथ प्रियधर्मज्ञ करुणानाथ वत्सल त्वया हतेन निहता वयं ते सगृहप्रजाः त्वया विरहिता पत्या पुरीयं पुरुषर्षभ न शोभते वयम् इव निवृत्तोत्सवमङ्गला अनागसां त्वं भूतानां कृतवान् द्रोहमुल्भनं तेने मां भोदशां नीतो भूतधृत्यो लभेतशं सर्वेषां इह भूतानां एष हि प्रभवाव्ययः गोप्ता च ततवध्यायी न क्वचित् सुखमेधते श्रीशुक उवाच राजयोषिताश्वास्य भगवान् लोकभावनः यामाहुर्लौकिकीं संस्थां हतानां समकारयत् मातरं पितरं चैव मोचयित्वात बन्धनात् कृष्णरामो ववन्धाते शिरसा स्पृश्य पादयोः देवकी वसुदेवश्च विज्ञाय जगदीश्वरो कृतसंवन्दनो पुत्रो सस्वजातेन शङ्कितो। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कंसवधो नाम चतुश्चत्वारिंशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ पञ्चचत्वारिंशोऽध्यायः। श्रीशुक उवाच पितरा उपलब्धार्तो विदित्वा पुरुषोत्तमः मा भूदिति निजां मायां तथा न जनमोहिनीम् उवाच पितरा वेद्य साग्रजः सात्वदर्शभः प्रश्रयावनतः प्रीणन् अम्बतातेति सादरं नास्मत्तो युवयोस्तात नित्योत्कण्ठितयोरपि बाल्यपौगण्डकैर्षोराः पुत्राभ्यामभवन् क्वचित् न लब्धो दैवहतयोः वासो नौ भवतन्तिके यां बालाः पितृके हस्ता विन्दन्ते लालितामुदं सर्वार्थसम्भवो देहो जनितः पोषितो यतः न तयोर्याति निर्वेशं पित्रोर्मर्त्यशतायुषा यस्तयोरात्मजः कल्प आत्मना च धनेन च वृत्तिं न दद्यातं प्रीत्य स्वमांसं खादयन्ति मातरं पितरं वृद्धं बाल्यां साध्वीं सुतं शिशुं गुरुं विप्रं प्रपन्नं च कल्पो बिभ्रश्व संमृतः तन्नावकल्पयोः कंसात् नित्यमुद्विग्नचेतसो गो मोघमेते व्यतिक्रान्ता दिवसा वामनर्चतोः
तत्क्षन्तुमर्हतस्तात मातर्नौ परतन्त्रयोः अकुर्वतोर्वां शुश्रूषां क्लिष्टयोर्दुर्हृदा भृशं श्रीशुक उवाच इति माया मनुष्यस्य हरेर्विश्वात्मनो गिरा मोहितो अङ्कमारोप्य परिष्वज्यापतुर्मुदं सिञ्चन्तावश्रुधाराभिः स्नेहपाशेन चावृतो न किञ्चिदूचतो राजन् बाष्पकण्ठो विमोहितो एवमश्वास्य पितरो भगवान् देवकीसुतः मातामहं तु ग्रसेनं यदूनामकरो नृपम् आगच्छास्मान् महाराजा प्रजाश्चाज्ञप्तुमर्हसि ययातिशापादयदुभिः नासितव्यं नृपासने मयि भृत्य उपासीने भवतो विबुधादयः बलिं हरन्त्यवनताः किमुतान्ये नराधिपागां सर्वान् स्वान् ज्ञातिसम्बन्धान् दिग्भ्यः कंसभयाकुलान् यदुवृष्ण्यन्धकमधु दाशार्ह कुकुरादिकान् सभाजितान् समाश्वास्य विदेशावासकर्षितान् न्यवासयत् स्वगेहेषु वित्तैः सन्तर्प्य विश्वकृते कृष्णसङ्कर्षणभुजैः गुप्ता लब्धमनोरथाः गृहेषु रेमिरे सिद्धाः कृष्णरामगतज्वराः वीक्षन्तो हरः प्रीता मुकुन्दवदनाम्बुजं नित्यं प्रमुदितं श्रीमत् सधस्यमितवीक्षणं तत्र प्रवयसोऽप्यासन् युवानोऽतिबलोजसः पिबन्धोक्षैर्मुकुन्दस्य मुकाम्बुजसुधां मुहुः अतनन्दं समासाद्य भगवान् देवकीसुतः सङ्कर्षणश्च राजेन्द्र परेष्वज्येतमूचतुः पितर्युवाभ्यां स्निग्धाभ्यां पोषितौ लालितौ वृषं पित्रोरभ्यधिका प्रीतिः आत्मजेष्वात्मनोऽपिः स पिता सा च जननी यौ पुष्णीतां स्वपुत्रवत् शिशून् बन्धुभिरुत्सृष्टान् अकल्पैः पोषरक्षणे यातयोऽयं व्रजं तात वयं च स्नेहदुःखितान् ज्ञातीन् वो द्रष्टुमेष्यामो विदाय सुहृदां सुखम् एवं सान्त्वय्य भगवान् नन्दं संव्रजमच्युतः वासोऽलङ्कारकुप्याद्यैः अर्हयामास सादरम् इत्युक्तस्तौ परिष्वज्य नन्दः प्रणयविह्वलः पूरयन्नश्रुभिर्नेत्रे सह गोपैर्व्रजं ययो अत शूरसुतो राजन् पुत्रयोः समकारयत् पुरोधसा ब्राह्मणैश्च यथावद्विजसंस्कृतिं तेभ्यो दाद दक्षिणा गावो रुक्ममाला स्वलङ्कृताः स्वलङ्कृतेभ्यः सम्पूज्य सवत्साः क्षौममालिनीः याः कृष्णरामजन्मर्क्षे मनोदत्ता महामतिः ताश्चादधाधनुस्मृत्य कंसेनाधर्मतो हृताः ततश्च लब्धसंस्कारो द्विजत्वं प्राप्य सुव्रतौ गर्गाद् यदुकुलाचार्याद् गायत्रं व्रतमास्थितो प्रभवो सर्वविद्यानां सर्वज्ञो जगदीश्वरो नान्यसिद्धामलज्ञानं गूहमानो नरेहितैः अतो गुरुकुले वासम् इच्छन्ता उपजग्मतुः काश्यं सान्दीपनिं नाम यवन्तीपुरवासिनम्
यतोपसाद्य तौ दान्तौ गुरौ वृत्तिमनिन्दितां ग्राहयन्तावुपेतौ स्म भक्त्या देवमिवादृतौ तयोर्द्विजवरस्तुष्टः शुद्धभावानुवृत्तिभिः प्रोवाच वेदानखिलान् साङ्गोपनिषदो गुरुः सरहस्यं धनुर्वेदं धर्मान्यायपतांस्तथा तथा चान्वीक्षिकीं विद्यां राजनीतिं च षड्विधां सर्वं नरवरश्रेष्ठो सर्वविद्याप्रवर्तकौ सकृन्निगतमात्रेण तौ संजगृहतुर्नृप अहोरात्रैश्चतुष्षष्ट्या संयत्तौ तावतीः कलाः गुरुदक्षिणयाचार्यं चन्दयामास तुर्नृप द्विजस्तयोस्तं महिमानमद्भुतं संलक्ष्य राजन्नतिमानुषीं मतिं सम्मन्त्र्य पत्न्या समहार्णवीमृतं बालं प्रभासे वरयां बभूवः तथेध्यतारुह्य महारथौ रथं प्रभासमासाद्य दुरन्तविक्रमौ वेलामुपवृज्य निषीददुः क्षणं सिन्दूर्विदित्वार्हणमाहरत्तयोः तमाग भगवानाशु गुरुपुत्रः प्रदीयतां योऽसा विहत्वयाग्रस्तो बालको महतोर्मिणां समुद्र उवाच नैवाहार्षमहं देव दैत्यः पञ्चजनो महान् अन्तर्जलचरः कृष्ण शङ्करोपधरोऽसुरः आस्ते तेनाहृतो नूनं तच्छ्रुत्वा सत्वरं प्रभुः जलमाविश्य तं हत्वा नापश्यद्वुदरेर्भकम् तदङ्गप्रभवं शङ्खम् आदाय रथमागमत् ततः संयमनीं नाम यमस्य दयितां पुरीं गत्वा जनार्दनशङ्खं प्रदद्मौ सहलायुधः शङ्खनिर्ह्राधमाकर्ण्य प्रजा संयमनो यमः तयोः सपर्यां महतीं चक्रे भक्त्युपबृंहिताम् उवाचावनत कृष्णं सर्वभूताशयालयं लीलामनुष्य हे विष्णु युवयोः करवाम किं श्रीभगवानुवाच गुरुपुत्रमिहानीतं निजकर्मनिबन्धनम् आनयस्व महाराज मच्चासनपुरस्कृतः ततेति तेनोपानीतं गुरुपुत्रं यथोत्तमौ दत्त्वा स्वगुरवे भूयो वृणीष्वेति तमूचतुः गुरुरुवाच सम्यक् सम्पादितो वत्स भवद्भ्यां गुरुनिष्क्रयः को नु युष्मद्विदगुरोः कामानामवशिष्यते गच्छतं स्वगृहं वीरो कीर्तिर्वामस्तु पावनी छन्दांस्ययातयामानि भवन्त्विह परत्र च गुरुनैव मनुज्ञातो रतेनानिलरंहसा आयातौ स्वपुरं तात पर्जन्यनिनदेन वै समनन्दन् प्रजा सर्वा दृष्ट्वा रामजनार्दनौ अपश्यन्त्यो बह्वहानि नष्टलब्धा धना इव। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गुरुपुत्रानयनं नाम पञ्चचत्वारिंशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।
ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ षट्चत्वारिंशोऽध्यायः। श्रीशुक उवाच वृष्णीनां प्रवरो मन्त्री कृष्णस्य दयितः सखा शिष्यो बृहस्पतेः साक्षाद् उद्धवो बुद्धिसत्तमः तमाग भगवान् प्रेष्ठं भक्तमेकान्तिनं क्वचित् गृहीत्वा पाणिना पाणिं प्रपन्नार्तिहरो हरिः गच्छोद्धव व्रजं सौम्य पित्रोर्नौ प्रीतिमावह गोपीनां मद्वियोगाधिं मत्सन्देशैर्विमोचय तामन्मनस्का मत्प्राणा मदर्ते त्यक्तदैहिकाः मामेव दयितं प्रेष्ठम् आत्मानं मनसा गताः ये त्यक्तलोकधर्माश्च मदर्ते तान् बिभर्म्यहम् मयि ताः प्रेयसां प्रेष्ठे दूरस्थे गोकुलस्त्रियः स्मरन्त्योऽङ्गविमुह्यन्ति विरहौत्कण्ठ्यविह्वलाः धारयन्त्यतिकृच्छ्रेण प्रायः प्राणान् कथञ्चन प्रत्यागमनसन्देशैः वल्लव्यो मे मदात्मिकाः। श्रीशुक उवाच इत्युक्त उद्धवो राजन् सन्देशं भर्तुरादृतः आधाय रथमारुह्य प्रययौ नन्दगोकुलं प्राप्तो नन्दव्रजं श्रीमान् निम्लोच्यति विभावसौ चन्नया न प्रविशतां पशूनां कुररेणुभिः वासितार्तेभियुध्यद्भिः नादितं शुष्मिभिर्वृषैः धावन्तीभिश्च वास्राभिः ऊधो भारैस्ववत्सकान् इतस्ततो विलङ्घद्भिः गोवत्सैर्मण्डितं सितैः गोदोहशब्दाभिरवं वेणूनां निस्वनेन च गायन्तीभिश्च कर्माणि शुभानि बलकृष्णयोः स्वलङ्कृताभिर्गोभिः गोपैश्च सुविराजितम् अग्न्यर्कातिथि गोविप्र पितृदेवार्चनान्वितैः धूपदीपैश्च माल्यैश्च गोपावासैर्मनोरमम् सर्वतः पुष्पितवनं द्विजालिकुलनादितं हंसकारण्डवाकीर्णैः पद्मषण्डैश्च मण्डितं तमागतं समागम्य कृष्णस्यानुचरं प्रियं नन्दः प्रीतः परिष्वज्य वासुदेवधियार्चयत् भोजितं परमानेन संविष्टं कशिपौ सुखं गतश्रमं पर्यपृच्छत् पादसंवाहनादिभिः कच्चिदङ्गमहाभाग सखान्नशूरनन्दनः आस्ते कुशल्यपत्न्याद्यैः युक्तो मुक्तसुहृद्भृतः दिष्ट्या कंसो हतः पापः सानुगस्वेन पाप्मना साधूनां धर्मशीलानां यदूनां द्वेष्टि यः सदा अपि स्मरति नः कृष्णो मातरं सुहृदः सखीन् गोपान् व्रजं चात्मनाथं गावो वृन्दावनं गिरिम् अप्यायास्यति गोविन्दः स्वजनान् सकृदीक्षितुं तर्हि द्रक्ष्याम तद्वक्त्रं सुनसं सुस्मिते क्षणं दावाग्निर्वातवर्षा च वृषसर्पा च रक्षिताः दुरत्ययेभ्यो मृत्युभ्यः कृष्णेन सुमहात्मना स्मरतां कृष्णवीर्याणि लीलापाङ्गनिरीक्षितं हसितं भाषितं चाङ्ग
सर्वान् शिथिलाः क्रियाः सरिचैलवनोद्देशान् मुकुन्दपदभूषितान् आक्रीडानीक्षमाणानां मनो याति तदात्मतां मन्ये कृष्णं च रामं च प्राप्ता विहसुरोत्तमौ सुराणां महधर्ताय गर्गस्य वचनं यथा कंसं नागायुतप्राणं मल्लो गजपतिं तथा अवधिष्ठां लीलयैव पशून् इव मृगाधिपः तालत्रयं महासारं धनुर्यष्टिमिवे भराटे बभञ्जैकेन हस्तेन सप्ताहम् अदधात् गिरिं प्रलम्बो धेनुको अरिष्टः तृणावर्तो बकादयः दैत्यासुरासुरजितो हता येनेह लीलया श्रीशुक उवाच इति संस्मृत्य नन्दः कृष्णानुरक्तधीः अत्युत्कण्ठो भवत्तूष्णीं प्रेम प्रसरविह्वलः यशोदावर्ण्यमानानि पुत्रस्य चरितानि च शृण्वन्त्यशृण्यवास्राक्षीत् स्नेहस्नुतपयोधरा तयोरित्थं भगवती कृष्णे नन्दयशोदयोः वीक्ष्यानुरागं परमं नन्दमावोद्धवो मुधा उद्धव उवाच युवां श्लाघ्यतमो नूनं देहिनां इह मानद नारायणे अखिल गुरौ यत्कृतामतिरीदृशी एतौ हि विश्वस्य च बीजयोनि रामो मुकुन्दः पुरुषः प्रधानम् अन्वीय भूतेषु विलक्षणस्य ज्ञानस्य चेशात इमौ पुराणौ यस्मिन् जनप्राणवियोगकाले क्षणं समावेश्य मनोविशुद्धं निर्हृत्य कर्माशयमाशु याति परां गतिं ब्रह्ममयोर्कवर्णः तस्मिन् भवान्तावकिलात्महेतौ नारायणे कारणमर्थ्यमूर्तौ भावं विधत्तां नितरां महात्मन् किं वावशिष्टं युवयोः कृत्यम् आगमिष्यत्यदीर्घेन कालेन व्रजमच्युतः प्रियं विदास्यते पित्रोः भगवान् सात्वतां पतिः हत्वा कंसं रङ्गमध्ये प्रतीपं सर्वसात्वतां यदाहवः समागत्य कृष्णः सत्यं करोति तत् मा किद्यतं महाभागो द्रक्ष्यतः कृष्णमन्तिके अन्तर्हृदि स भूतानाम् आस्ते ज्योतिरिवैधसी न यस्यास्ति प्रियः कश्चित् न प्रियो वास्यमानिनः नोत्तमो नाधमो नापि समानस्यासमोऽपि वा न माता न पिता तस्य न भार्या न सुतादयः नात्मीयो न परश्चापि न देहो जन्म एव च न चास्य कर्म वा लोके सदसन्मिश्रयोनिषु क्रीडार्थः सोऽपि साधूनां परित्राणाय कल्पते सत्वं रजस्तम इति भजते निर्गुणो गुणान् क्रीडन्नतीतोऽत्र गुणैः सृजत्यवतिहन्त्यजः यथा भ्रमरका तृष्ण्या भ्राम्यतीव महीयते चित्ते कर्तरि तत्रात्मा कर्तेवाहं धिया स्मृतः युवयोर्येव नैवायम् आत्मजो भगवान् हरिः सर्वेषामात्मजो ह्यात्मा पिता माता स ईश्वरः दृष्टं श्रुतं भूतभवद्भविष्यत्
स्तास्नुश्चरिष्णुर्महदल्पकं च विनाच्युताद्वस्तुतरां न वाच्यं स एवं सर्वं परमार्थभूतः एवं निशासा भ्रुवतोर्व्यतीता नन्दस्य कृष्णानुचरस्य राजन् गोप्यः समुत्थाय निरूप्य दीपान् वास्तून् समभ्यच्य दधीन्यमन्तन् तादीपदीप्तैर्मणिभिर्विरेजो रज्जोर्विकर्षद्भुजकङ्कणस्रजः चलन्नितम्बस्तनहारकुण्डल त्विषत्कपोलारुणकुङ्कुमाननाः उद्गायतीनाम् अरविन्दलोचनं व्रजाङ्गनानां दिवमस्पृशध्वनिः दग्नश्च निर्मन्थनशब्दमिश्रितो निरस्यते येन दिशाममङ्गलम् भगवद्युतिते सूर्ये नन्दद्वारिव्रजौकसः दृष्ट्वा रतं शातकौम्भं कस्यायम् इति चाब्रुवन् अक्रूरागतः किं वा यः कंसस्यार्थसाधकः येन नीतो मधुपुरीं कृष्णकमललोचनः किं साधयिष्यत्यस्माभिः भर्तुः प्रीतस्य निष्कृतिम् इति स्त्रीणां वदन्तीनाम् उद्धवो घातकृताह्निकः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे नन्दशोकापनयनं नाम षट्चत्वारिंशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।